लीलाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। शास्त्रकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं प्रणतोऽस्मि मुनित्रयं श्रोत्रादं टीचणैर्गुण्यैर्महर्षिभ्यः स्तूयमानः पूर्णाम्। इदानीं सूत्रकृतन्तप्रकरणस्य ष्टात्पदान्ता इति सूत्रपर्यन्तम् अस्माकं विवरणं प्रवृत्तम्। अतः वयम् इदानीम् अग्रे गच्छामः। तत्र अग्रिमं सूत्रमस्ति आवश्यक आथमर्ण्ययोर्निनिः इति अग्रिमं सूत्रम्। आवश्यक आथमर्ण्ययोः निनिः इति तत्र अग्रिमं सूत्रं तृतीय अध्यायस्य तृतीयपादे निनि इति प्रत्ययः विधीयते। निनि प्रत्यय विधायकं सूत्रमेतत्। कस्मिन् कस्मिन् अर्थे आवश्यकम् इत्यर्थे आधमर्ण्यम् आधमर्ण्यम् इति वयं जानीमः ऋणविशिष्ट विषयः। आधमर्ण्यविषये यः अधमर्णः भवति तस्य भावः आधमर्ण्यम् इति अस्ति। आवश्यक आधमर्ण्ययोः इति अस्ति। तत्र पश्यामः वयं सूत्रं पश्यामः। तत्र अवश्यं भावः आवश्यकम् इति अस्ति। अवश्यं भावः आवश्यकम् इति अस्ति। अधमर्णस्य भावः आधमर्ण्यम् इत्यपि अस्ति। इति तस्य विवरणमस्ति। अवश्यं भावः आवश्यकम्, अधमर्णस्य भावः आधमर्ण्यम्, आवश्यकं च आधमर्ण्यं च तयोः इतरेतरयोगद्वन्द्वः आवश्यक आधमर्ण्ये तयोः आवश्यक आधमर्ण्ययोः इति तस्य विग्रहवाक्यमस्ति। आवश्यक आधमर्ण्ययोः इत्यस्य विग्रहवाक्यम् एवं भवति। तद् सप्तमी द्विवचनमस्ति। निनिः इति प्रथमा एकवचनमस्ति। कृत् इति अनुवर्तते। अन्ये सर्वं यथा पूर्वं प्रत्ययः परश्च आद्युदात्तश्च धातोः इति अधिकाराः। एवमस्ति। अवश्यं भावः आवश्यकम्, उपाधिरयं न उपपदम्। अत्र आवश्यकम् इति उपपदम् इति नास्ति। अवश्यं भावविशिष्टे आधमर्ण्यविशिष्टे च कर्तरिवाच्ये धातोः निनि प्रत्ययः भवति इति सूत्रम्। किमस्ति? अवश्यं भावविशिष्टे आधमर्ण्यविशिष्टे च इति अस्ति। आवश्यकम् इत्यर्थे द्योत्ये, आधमर्ण्ये अर्थे द्योत्ये कर्तृवाच्ये कर्तृवाच्यमस्ति चेत् तत्र धातोः निनि प्रत्ययः भवति इति अस्ति। निनि प्रत्ययः भवति। निनि प्रत्ययः भवति चेत् तत्र सिद्धान्तकौमुद्यां तत्र अर्थः नास्ति, स्पष्टता अस्ति इति कृत्वा तत्र नास्ति। अवश्यंकारी शतं दायी इति उदाहरणद्वयं तत्र दत्तमस्ति। कर्तरिकृदित्येव इति बालमनोरमायाम् अस्ति। अन्यत् अत्र अधिकविवरणं नास्ति। अवश्यंकारी इति अस्ति। अवश्यमित्यव्ययं, शतं दायी इति अकेनोर्भविष्यदाधमर्ण्ययोः इति षष्ठी न भवति इत्यपि उक्तम्। एतावदेव बालमनोरमायां विवरणमस्ति। अधिकविवरणं तत्र बालमनोरमायां तस्मिन् विषये नास्ति इत्यर्थः। तर्हि आवश्यक आधमर्ण्ययोः निनि इति तत्र सूत्रं, तस्य विवरणम् उदाहरणं पश्यामः वयम्। उदाहरणमस्ति, प्रथमम् उदाहरणमस्ति अवश्यंकारी इति प्रथमम् उदाहरणम्। अवश्यंकारी इत्यत्र पश्यामः। तस्य एवमस्ति, अवश्यं करोति इति तस्य अवश्यं करोति इति अवश्यंकारी इति भवति। अवश्य इति उपपदमस्ति। अवश्य अनन्तरं कृ इति अस्ति। आवश्यक अधमर्ण्ययोर्निनिः इति निनि प्रत्ययः। निनि प्रत्यये इकारः अवशिष्यते।
इन इति अवशिष्यते। इन इति अवशिष्यते चेत् तत्र एवं प्रक्रिया भवति। अवश्य अवश्य इति भवति, कृ इति भवति, निनि निनि इत्यस्य इन् इति अवशिष्यते। एवं भवति। तर्हि अवश्य अचोजनिति इति अचोजनिति इति तत्र भवति। अचोजनिति इति वृद्धि भवति चेत् कृ कार् इति भवति। कार् इति भवति चेत् मिलित्वा तत्र कारिन् इति भवति। कारिन् इति। तर्हि अवश्य अनन्तरं कारिन् इति भवति। तत्र समासः भवति मयूरव्यंसकादिभ्यश्च मयूरव्यंसकादयश्च इति तत्र समासः भवति। तत्र तत्पुरुषसमासः मयूरव्यंसक तत् मकारस्य पुनः क्षम्यताम् अवश्यम् इति अस्ति। एकवर्णः गतः। अवश्यम् अवश्यम् इति अस्ति। एवम् अस्ति। तर्हि तत्र किं भवति, इदानीं समासः भवति अवश्यं प्लस् कारि तत्र मयूरव्यंसकादेश्च इति। तदनन्तरं मकारस्य स्थाने तत्र परसवर्णः अनुस्वारस्य हि परसवर्णः इति अनुस्वारः अनुस्वारस्य परसवर्णः तत्र मकारस्य स्थाने ङकारः भवति। तर्हि अवश्यङ्कारी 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 इति भवति। अवश्यङ्कारी इति प्रातिपदिकं भवति। क्षम्यताम्। अवश्यम् अवश्यङ्कारी कारि इति प्रातिपदिकं भवति। तस्मात् प्रक्रिया भवति हलन्त अवश्यङ्कारी इति तत्र अन्य सर्वं नकारस्य लोपः इत्यादिकं यथा पूर्वं भूत्वा तत्र अवश्यङ्कारी इति तत्र रूपं भवति। तत्र एवं भवति अवश्यङ्कारी इति प्रथम एकवचने रूपं भवति। अन्य प्रक्रियाम् अहम् इदानीं विवरणं न करिष्यामि, तत्र महान् समयः भवति। इतः पूर्वमपि अहं बहुवारं हलन्तविषयाणां तत्र विवरणं कृतवान् अस्मि। कारिन् इति सुप्रत्ययः भवति, पुनः तस्य दीर्घः भवति, एतत् सर्वं नकारस्य लोपः भवति। एतत् सर्वं यथा पूर्वं भवति, सुप्रत्ययस्य लोपः भवति। अवश्यं कारी इति तत्र एकं रूपं भवति। तद् एकं प्रथमम् उदाहरणम् अवश्यं करोति इति अवश्यङ्कारी इति अस्ति। अनन्तरं द्वितीयम् उदाहरणमस्ति, तद् आधमर्ण्यस्य उदाहरणमस्ति शतं दायी इति अपरम् उदाहरणमस्ति। शतं दायी इति अस्ति। शतं दायी इति तत्र एवमस्ति। अवश्यं कारी अवश्यं कारिणो अवश्यं शतं दायी इत्यत्र तत्र किं भवति, दा धातु यदा शतस्य ऋणं यस्य अस्ति इति शतं दायी इति, यस्य शतं केनापि स्वीकृतवान् तर्हि तस्य अस्ति शतं दायी, तेन शतं प्रत्यर्पणीयं, शतेन सह अधमर्णः इत्यर्थे शतं दायी इति अस्ति। दा धातु, दा धातोः निनि प्रत्ययः भूत्वा तत्र आतो युक् चिङ्कृतोः इति तत्र युक् एतत् सर्वं भवति। शतम् इति अस्ति। एवं शतम् इति भवति। दा धातु, दा धातोः निनि प्रत्ययः भवति चेत् एवम् इन् इति अवशिष्यते। एवं भवति। तर्हि शतं भवति। दा धातोः आतो युक् चिङ्कृतोः इति तत्र युक् आगमः भवति। तर्हि दाय इति भवति। युक् आगमः भवति चेत् दाय इति भवति। दा युक्कागमे अनुबन्धलोपे य इति अवशिष्यते। य इति अवशिष्यते। तदनन्तरम् इन् इति भवति। एवं भवति। तर्हि मिलित्वा तत्र किं भवति, शतम् एवं भवति दायिन् इति भवति। शतं दायिन् इति भवति। दायी दायिनौ दायिनः इति अस्ति। तत्र दायी इति तस्य स्वादिकार्यं भूत्वा दायी इति भवति। शतम् इति मकारः मोनुस्वारः, तस्य वापदान्तः इति विकल्पेन परसवर्णः, शतं दायी इति एकं रूपं भवति।
परसवर्णः यदि न भवति तर्हि शतं दायि इत्येव भवति, असमस्तपदं भवति। अत्र अकेनोर्भविष्यदाधमर्ण्ययोः इति एकं सूत्रमस्ति। तेन सूत्रेण तत्र षष्ठीनिषेधः अस्ति। षष्ठीनिषेधः अस्ति इति कृत्वा तत्र शतम् इति द्वितीया विभक्तौ एव भवति इति। एतत् अकेनोर्भविष्यदाधमर्ण्ययोः इति सूत्रमपि अस्माभिः पूर्वं दृष्टमस्ति। तेन यदि अत्र अनुस्वारस्य परसवर्ण इत्यादिकं भवति चेत् एवं भवति, एवं रूपं भवति, शतं दायि इति रूपं भवति प्रथम एकवचने। कारणं तत्र वैकल्पिकमस्ति, तत्र परसवर्णत्वं वैकल्पिकमस्ति। वैकल्पिकमस्ति इति कृत्वा यदि परसवर्णः न भवति तर्हि शतं दायि इत्येव रूपं भवति इति रूपद्वयं तस्य अस्ति। एतावदेव एतस्य सूत्रस्य विवरणमस्ति। तर्हि अवश्यंकारी अनन्तरं शतं दायि इति तत्र एतत् उदाहरणद्वयमस्ति। एतस्मिन्नेव अर्थे कृत्यप्रत्ययाः अपि भवन्ति। अर्थात् आवश्यकार्थे अनन्तरम् आधमर्ण्यार्थे कृत्यप्रत्ययाः अपि भवन्ति। तस्य विवरणं कर्तुम् आचार्यः कृत्याश्च इति सूत्रम् आरब्धवान्। कृत्याश्च इति अग्रिमं सूत्रं, तत्र तस्य विवरणं पश्यामः। कृत्याः च इति द्विपदं सूत्रं, तत्र कृत्याः च इति द्विपदं सूत्रं। तत्र कृत्याः च इत्यत्र आवश्यकाधमर्ण्ययोः इति पूर्वसूत्रात् अनुवर्तते, कृत् इति अनुवर्तते। अनन्तरम् अधिकारः यथा पूर्वं प्रत्ययः परश्च आद्युदात्तश्च धातोः इति तत्र अधिकाराः भवन्ति। तत्सर्वं यथा पूर्वं तत्र भवति, तत्र भेदः नास्ति। पुनः किमस्ति तत्र आवश्यकाधमर्ण्ययोः इति अनुवर्तते इति काशिका, तत्पूर्वं मया उक्तम्। आवश्यकाधमर्ण्ययोः इति अनुवर्तते। तत्र कृत्यसप्ञकाश्च प्रत्ययाः, तत्र किञ्चित् मुद्रणदोषः इव दृश्यते। कृत्यसप्ञकाश्च प्रत्ययाः आवश्यकाधमर्ण्ययोरित्युपाधिभूतयोः धातोः भवन्ति इति तत्र विवरणं दत्तमस्ति। इत्युक्ते तस्य सरलतया एवमस्ति, आवश्यकम् इत्यर्थे, आधमर्ण्यम् इत्यर्थे च इति वाच्ये, अर्थे वाच्ये इति वाच्ये धातोः कृत्सप्ञकप्रत्ययाः अपि भवन्ति इति। कृत्सप्ञकाश्च प्रत्ययाः आवश्यक आधिमर्ण्ययोः उपाधिभूतयोः धातोः इत्युक्ते वाच्ययोः धातोः भवन्ति इत्यर्थः। आवश्यक अधमर्ण्ययोः वाच्ययोः धातोः किं भवति? कृत्यसप्ञकाः प्रत्ययाः भवन्ति। कृत्यसप्ञकाः प्रत्ययाः अत्रापि भवन्ति। कृत्यप्रत्ययाः इति न, येषां कृत्यसप्ञाः सन्ति तादृशाः प्रत्ययाः भवन्ति खलु। यदा तव्य तव्यानि यर् अस्ति, यत् अस्ति, केप् अस्ति इत्यादि धातु इत्यादि प्रत्ययाः अत्रापि भवितुम् अर्हन्ति इति अर्थः। तत्र पश्यतु, आवश्यक अधमर्ण्ययोरित्येव इति सिद्धान्तकौमुद्याम् अस्ति। आवश्यक अधमर्ण्ययोरित्येव समानार्थः पूर्वतनसूत्रात् आवश्यक अधमर्ण्ययोः इति स्वीकृतम् अस्माभिः। तत्र पश्यतु, अवश्यं हरिः सेव्यः इति एकम् उदाहरणं तत्र दत्तमस्ति। अवश्यं हरिः सेव्यः इति एकम् उदाहरणम्। अत्र कस्यापि विवरणं किमपि नास्ति। अत्र एवम् उक्तं, कृत्याश्च इत्यादि बालमनोरमा सत्यं स्पष्टम् इत्युक्तं। तत्र स्पष्टम् इत्युक्ते तत्र विवरणं स्पष्टमस्ति, तत्र विशेषतया किमपि वक्तव्यं नास्ति इति तस्य आशयः। तत्र आवश्यक आधमर्ण्ययोः अवश्यं हरिः सेव्यः इति अस्ति। पश्यतु, आवश्यकम् इत्यर्थे हरिः अवश्यं सेव्यः इत्यर्थे तत्र सेव्यः इति पदमस्ति। तत्र सेव्यः इति अस्ति। हरि अवश्य सेवनीयः अस्ति, हरिः अवश्यं सेवनीयः अस्ति इत्यर्थः तस्य। तत्र एवमस्ति, सेव्यः इति शब्दः, तत्र विशेषतया तस्य प्रक्रिया इति किमपि नास्ति। वयं जानीमः, शेव्र सेवने इति धातुः अस्ति। शेव्र सेवने इति धातुः अस्ति, तस्मात् अयं शब्दः भवति सेव्। सेव् धातु, यदा प्रक्रियादशायां तु सेव् इति भवति। मूलतः धातु शेव्र इति भवति, परन्तु प्रक्रियायां सेव् इति भवति। सेव् धातु, सेव् धातोः
यत् सेव धातोः कृत्यप्रत्ययः भवति। सेवयातोः कृत्यसंज्ञकः अत्र ण्यत् प्रत्ययः भवति। ण्यत् प्रत्ययः भवति। ण्यत् प्रत्ययः भवति चेत् एवं प्रक्रिया भवति। सेव इति भवति, अनन्तरं ण्यत् भवति। सेव सेव इति भवति धातु, तस्मात् ण्यत् प्रत्ययः। ण्यत् प्रत्यये य इति अवशिष्यते। प्रत्ययः ण्यत् प्रत्ययः प्रत्ययानुबन्धलोभे य इति अवशिष्यते। तर्हि अत्र एवं सेव्य इति भवति। सेव्य इति भवति। अत्र सेव्य इति स्थिते तत्र तस्मात् सुप्रत्यये तस्य रुत्वे विसर्गे अत्र नपुंसकलिङ्गविषयः नास्ति। तत्र सेव सेव्य सेव्यः हरिः इति अस्ति। सुप्रत्ययस्य रुत्वे विसर्गे सेव्यः इति तत्र रूपं भवति। सेव्यः इति तत्र रूपमस्ति। तदस्ति एकम् उदाहरणं दत्तमस्ति। अपरम् उदाहरणं तत्र अस्ति शतं देयम् इति पूर्वं दृष्टम् अस्माभिः। तदेव उदाहरणम् अत्रापि शतं देयम् इति अस्ति। शतं देयम् इत्यत्र वयं जानीमः धातोः तत्र किं भवति? धातु कृत्यसंज्ञकः यत् प्रत्ययः भवति। अत्र यत् प्रत्ययान्तः शब्दः अस्ति। यत् प्रत्ययान्तः अस्ति। धातु दा इति धातुः अस्ति। धातोः यत् प्रत्ययः, यत् प्रत्ययः स्पष्टतार्थं लिखितवान् अस्ति। तत्र धातु यत् प्रत्ययः तत्र दा इति आकारस्य ईद्यति इति सूत्रं भवन्तः स्मरन्ति। ईद्यति यत् परे ईकारस्य तत्र किम् ईकार तत्र आकारस्य ईकार एकाराद् ईद्यति इति भवति। ईद्यति इति सूत्रेण आकारस्य ईकारः भवति, ईकारादेशः भवति। तर्हि दी इति भवति, दीय इति भवति। दीय इति स्थिते पुनः तत्र गुणः भवति। गुणः भूत्वा दे इति भवति। सार्वधातुकम् अर्धधातुकम् देय इति भवति। देय इति शब्दः। देय सुप्रत्ययः, सुप्रत्ययस्य अमादेशे पूर्वरूपे देयम् इति तत्र व्युत्पत्तिः। एवं व्युत्पत्तिः भवति देयम् इत्यस्य। यद्यपि वयम् एतां प्रक्रियामपि वयं कृत्यप्रकरणे अस्माभिः दृष्टमस्ति एतादृश उदाहरणानि। तस्मात् अत्र अधिकविवरणस्य आवश्यकता नास्ति। एतावदस्ति तस्य विवरणमस्ति। एतदस्ति कृत्याश्च इत्यस्य उदाहरणानि। कृत्याश्च इत्यस्य उदाहरणानि दृष्ट्वा वयं पुनः अग्रे गच्छामः। अग्रिमम् उदाहरणम् अग्रिमं सूत्रं प्रति गच्छामः। कृत्याश्च इति सूत्रं तिक्तौ च संज्ञायाम् इति अग्रिमं सूत्रं पश्यतु। तिक्तौ च संज्ञायाम् इति अस्ति। तत्र तिच् इति एकः प्रत्ययः, क्त इति अपरः प्रत्ययः। तिच् तिच् अनन्तरं क्त। एकक्षणम्। पश्यतु, तत्र विग्रहवाक्यमस्ति तिच्च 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 च क्तश्च। तिच् तिच्च तश्च क्तिच् तौ इति भवति। तिच् तौ इति भवति। तिच्च तौ च तच्च तिच् तौ इति अस्ति। तदनन्तरं पुनः तस्य तिच्चौ इति प्रथमा द्विवचनं, च इति अव्ययं, संज्ञायाम् इति सप्तमी एकवचनं। कृत्प्रत्ययः प्रत्ययद्वयं विधीयते। प्रत्ययद्वयम् अत्र विधीयते। तिच्च तच्च आशिषि लिङ्गलोड अत्र अनुवृत्तिः न दत्तमस्ति, परन्तु अत्र अनुवृत्तिः अस्ति।
आशिषि लिङ्लोटौ इति इतः पूर्वसूत्रमस्ति। आशिषि लिङ्लोटौ इति सूत्रमस्ति। तत्र पश्यतु, एतस्मात् सूत्रात् आशिषि इति अत्र अनुवर्तते। आशिषि लिङ्लोटौ इति सूत्रात् आशिषि इति अत्र अनुवर्तते। तस्मादेव अत्र आशिषि आशीर्वादार्थे भवति। तदेव तत्र पश्यतु, अत्र बालमनोरमायामस्य आशिषि लिङ्लोडौ इत्यतः तदनुवृत्तेः इति भावः। आशिषि लिङ्लोडौ इति सूत्रात् अत्र आशिषि इति अनुवृत्ति अस्ति, अस्मिन् दर्शितं नास्ति। आशिषः विषये धातोः तिच् प्रत्ययः अथवा तप् प्रत्ययः भवति इत्यर्थः। समुदायेन चेत् संज्ञा गम्यते इत्युक्ते तस्य यदा प्रत्यययोगानन्तरं तस्य आशीर्वादार्थः यदि भवति, आशीर्वादार्थः यदि भासते, तर्हि तत्र वाच्ये तत्र एवं प्रत्ययः भवति। एवं तस्य नियमः अस्ति। तत्र सूत्रार्थः तु स्पष्टः अस्ति। एतदेव अस्ति, धातोः तिच्च तश्च स्यात् आशिषि संज्ञायाम् इति अस्ति। अत्र धातोः एवं भवति। तत्र पूर्वम् अस्माभिः दृष्टमस्ति, ति तु त्र इति सूत्रं तत्पूर्वम् अस्माभिः पठितं। पश्यतु, ति तु त्र त थ सि सु सर कसयेषु च इति तत्र सूत्रमस्ति। तद् इट् निषेधकसूत्रमस्ति। इडागमः न भवति इति अस्ति। ति तु इत्यादि प्रत्ययाः यदि परे भवन्ति, त इत्यादिकं भवन्ति चेत् इडागमनिषेधः भवति। ति तु त्र त थ सि सु सर क स इत्येतेषु कृत्सु इडागमः न भवति इति अस्ति। तद् आचार्यः अत्र स्मारयति अस्मान्, तावदेव अस्ति अत्र। तदर्थमेव एतद् दत्तमस्ति। एतद् आचार्यः अत्र स्मारयति, नेट् इति स्मारयितुम् अत्र इदं सूत्रम् अत्र आचार्यः तत्र केवलं दर्शयितुम् उक्तमस्ति। पश्यतु, तत्र आशीर्वादार्थः भवति। कथं? भवतात् भूतिः इति अस्ति। भूतिः इति शब्दः आशीर्वादार्थे। भूतिः इति एवं भवतु इत्यर्थे भूतिः इति, भवतात् इत्यर्थे भूतिः इति तत्र प्रयोगः भवति। तत्र एवमस्ति, भवतु भवतात् इत्यर्थे भवति, भवतात् इति भूतिः। तत्र भूधातोः तिच् प्रत्ययः भवति। तत्र अन्यत् किमपि नास्ति। भूधातोः प्रत्ययः तिच् मध्ये ककारः इत् भवति, चकारः इत् भवति। तर्हि अवशिष्यते ति, ककारस्य संज्ञा, चकारस्य संज्ञा, तिच् इत्यत्र अवशिष्यते ति। तर्हि मिलित्वा भूति इति भवति। भूति, तस्मात् सुप्रत्यये रुत्वे विसर्गे भूतिः इति भवति। तदेव तत्र दत्तमस्ति, भूतिः इति। तत्र किङिति च इति गुणनिषेधः भवति, अन्यथा भो भवति स्म, परन्तु अत्र गुणस्य निषेधः भवति, क इत्यस्ति इति कृत्वा एवं भवति। तर्हि एतावदेव तस्य विवरणमस्ति। तर्हि भूतिः इति तत्र सिद्धरूपं भवति। भूतिः इति सिद्धरूपं। तद् एकमेव तत्र उदाहरणमस्ति, भूतिः इति। एतादृशशब्दः, एषः शब्दः बहु प्रसिद्धः शब्दः, साधारणतः लोके प्रयोगे दृश्यते। तत्र एवमस्ति। इदानीम् अग्रिमं सूत्रमस्ति, आनुषङ्गिकं सूत्रमस्ति, भिन्नं प्रकरणम्। इदानीं भवन्तः द्रष्टुं शक्नुवन्ति। नक्तिचि दीर्घश्च इति अस्ति। अत्र षष्ठाध्यायस्य चतुर्थपादस्य 49तमं सूत्रं नक्तिचि दीर्घश्च इति सूत्रमस्ति। तत्र न इति अव्ययमस्ति, तिचि इति सप्तम्यन्तं, दीर्घः इति प्रथमान्तं, च इति अव्ययम्।
तत्र किञ्चित् अनुवृत्ति अस्ति, दर्शयामि, दीर्घमस्ति। अनुवृत्ति तदा पूर्वतनसूत्रमस्ति, पश्यतु। अनुदात्तोपदेश वनति तनोति आदीनाम् इति तत्र दीर्घं सूत्रं पश्यतु। अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति सूत्रमस्ति। एतत् पूर्वसूत्रमस्ति। अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिकः अनुनासिकलोपः झलि किङिति च इति। तस्माद् सर्वं तत्र अनुवर्तते। पश्यतु, अनुदात्तोपदेशवनति तनोत्यादीनाम् अनुनासिकः अनुनासिकलोपः पुनः नलोपः इत्यपि अनुवर्तते। पश्यतु, स्नान्नलोपः इति सूत्रं, तस्मात् सूत्रात् नलोपः इति भवति। अनन्तरं दीर्घश्च इत्यपि उक्तम्। इत्युक्ते तिच् प्रत्यये परतः अनुदात्तोपदेशादीनां किं भवति? अनुनासिकलोपः भवति। अनुनासिकलोपः भवति, तत्र दीर्घश्च न भवति इति अस्ति। दीर्घश्च न भवति इति अस्ति। किं किम् अस्ति? तिचि परतः अनुदात्तोपदेशादीनाम् अनुनासिकलोपः दीर्घश्च न भवति। तत्र एतद् अस्माभिः द्रष्टव्यं भवति। अनुनासिकस्य द्विचलोः किङिति इति एकः दीर्घः अस्ति। तद् दीर्घः अपि न भवति, सोऽपि प्रतिषिध्यते। अनुनासिकलोपे प्रतिषिध्ये अनुनासिकस्य द्विचलोः किङिति इति दीर्घः प्राप्नोति, सोऽपि प्रतिषिध्यते इत्यर्थः। इति तत्र तदेव तत्र सिद्धान्तकौमुद्यामपि अनिटां वनति तनोत्यादीनां च दीर्घानुनासिकलोपौ दीर्घ अनुनासिकलोपौ न स्तः तिचि परे इति अस्ति। तद् विषयद्वयम् अत्र अस्ति। एकं तु अनुनासिकलोपस्य निषेधः, अपरं तु दीर्घस्य निषेधः इति विषयद्वयम् अत्र प्रतिपादयति। इट् रहित अनुदात्तोपदेश वन तन आदि धातुभ्यः अनुनासिकलोपः यद्भवति तन्न भवति। धातोः दीर्घः भवति स्म तदपि न भवति इति अत्र एतस्य सूत्रस्य अर्थः। अर्थात् विषयद्वयं तत्र केन सूत्रेण तत्र एतद् अनुदात्तोपदेशवनति तनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति सूत्रेण विधीयमानः अनुनासिकलोपः न भवति। अनुनासिकस्य द्विझलोः किङिति इति सूत्रेण विधीयमानः दीर्घः अपि अत्र न भवति इति निषेधद्वयम् अनेन सूत्रेण भवति। न तिचि दीर्घश्च इति सूत्रम्। तत्र पश्यामः वयं, तत्रापि अर्थः समानः अस्ति। तत्र शान्तिः भवतु, यन्तिः, रन्तिः, वन्तिः इत्यादि उदाहरणानि सन्ति। तन्तिः इत्यादि सर्वम् आशीर्वादार्थे अस्ति। तत्र प्रथमं पश्यतु उदाहरणम्। एकं पश्यामः चेत् अन्य सर्वं समानमस्ति, करणीयं किमपि नास्ति। तत्र पश्यतु, यन्तिः इति रूपमस्ति। यन्तिः यमु उपरमे इति धातु। यमु उपरमे इति धातु अस्ति। तस्मात् तिच् प्रत्ययः एवं भवति। यम उपरमे इति तत्र धातु। तिचौ तिच्तौ च संज्ञायाम् इति सूत्रेण तिच् प्रत्ययः, पूर्वसूत्रं स्मरतु। तेन सूत्रेण तिच् प्रत्ययः भवति। तिच् प्रत्ययः भवति। तदनन्तरं पुनः तस्मात् तत्र अनुबन्धलोपे किं भवति? ति इति भवति। अत्र अनुदात्तोपदेशवनतितनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति सूत्रेण तत्र किं भवितुमर्हति?
अत्र अनुनासिकस्य लोपः भवितुम् अर्हति, तस्य निषेधः क्रियते अनेन सूत्रेण। तर्हि यम इत्येव भवति। तदनन्तरं पुनः अपरमस्ति धातोः दीर्घः अनुनासिकस्य क्विझलोः किङिति इति सूत्रेण तत्र किं भवति स्म, धातोः दीर्घः भवति स्म, तदपि अत्र न भवति अनेन सूत्रेण। तस्मात् यम ति इत्येव भवति। यम ति इति स्थिते तत्र किं भवति, यम ति इति स्थिते नश्चापदान्तस्य झलि इति अनुस्वारः, तस्य अनुस्वारस्य ऐ परसवर्णः इति परसवर्णः, तर्हि तत्र यन्ति इति भवति। यन्ति इति भवति मिलित्वा अनुस्वारस्य ऐ परसवर्णः इति यन्ति। तत्र सुप्रत्ययरुक्ते विसर्गे यन्तिः भूतिः इव यन्तिः इति रूपं भवति। एवमेव अन्यरूपाणि द्रष्टव्यानि। तद् अन्यरूपाणि तत्र दत्तानि सन्ति। यदा रम धातुः अस्ति, रम धातोः चेत् रन्तिः इति रूपं भवति। वनसंभक्तौ इति धातु, वनसंभक्तौ इति धातु अस्ति। पश्यतु, वन एतत् धातु अस्ति, वन संभक्तौ इति वनति। वयं जानीमः, एतत् पूर्वमपि अस्माभिः दृष्टमस्ति। वन संभक्तौ इति धातोः वनति इति भवति। तनु विस्तारे इति धातु, तनु विस्तारे इति धातोः तन्तिः इति एवं रूपाणि तत्र भवन्ति। एवं चत्वारि उदाहरणानि तत्र दत्तानि सन्ति। तावदेव तत्र तस्य विवरणम् अस्ति। तत्र यन्तिः, रन्तिः, वन्तिः, अनन्तरं तन्तिः इति उदाहरणानि। एतावत् तत्र तस्य सूत्रस्य विवरणम् अस्ति, एकैकं शब्दं। सामान्यतः एतत् वेदे एव अधिकप्रयोगाः भवन्ति एतेषां सर्वं। यदा तन्ती नाम रज्जु इव अस्ति, किञ्चित् एव तन्ती नाम दीर्घप्रसारिता रज्जुः। लोके तु ततिः तातिरित्येव सामान्यतः वेदे एतस्य प्रयोगाः भवन्ति इति तत्र कुत्र दृश्यते, वाचस्पत्ये दृश्यते। एवं एतावदेव तस्य विवरणं करणीयमस्ति। तस्य सूत्रस्य विवरणम् अत्र समाप्तं। तदनन्तरं वयम् अग्रे गच्छामः। सनः इचि लोपश्च अस्य अन्यतरस्याम् इति अस्ति। एतदपि आनुषङ्गिकं सूत्रं। पूर्वतन आनुषङ्गिकं यदा प्रकरणं तदेव षष्ठाध्यायस्य सूत्रमस्ति। अस्माकं प्रकरणं तृतीयाध्याये चलति। पश्यतु, सनः तिचि लोपश्चास्य अन्यतरस्याम् इति अस्ति। सनः तिचि लोपश्चास्यान्यतरस्याम्, सनः तिचि लोपश्चास्यान्यतरस्याम्। सूत्रमेवमस्ति, पदच्छेदः सनः तिचि लोपः च अस्य अन्यतरस्याम् इति तत्र पदानि सन्ति। सनः इति षष्ठी एकवचनं, तिचि इति सप्तमी एकवचनं, लोपः इति प्रथमा एकवचनं, च इति अव्ययम्, अस्य इति षष्ठी एकवचनम्, अन्यतरस्याम् इति अस्ति। तत्र एवं 1 2 3 4 5 6 षट्पदं सूत्रमेतत्। आत् इति अनुवर्तते। विड्वनोरनुनासिकस्यात् इति सूत्रम्। विड्वनोरनुनासिकस्यात् इति सूत्रात् आत् इति अनुवर्तते। नलोपः इति अनुवर्तते। अत्र श्नान्नलोपः इति नलोपः इत्यपि अर्थः। तत्र सूत्रार्थः अस्ति, सनोतेः अङ्गस्य तिचि प्रत्यये परतः आकारः आदेशः भवति, लोपश्च अस्य अन्यतरस्याम्। वैकल्पिकं सूत्रम्। तिच् प्रत्यये परे कस्मात्, सन धातु, सन धातोः साति, सन धातु
सन धातोः आशीर्वादार्थे तत्र यदा आशीर्वादार्थे वयं जानीमः आशिषि लिङ् लोटौ इति नियमानुसारं सनुतात् इति भवति। तस्मिन्नेव अर्थे तिच् तिचौ इति तिच् प्रत्ययः वा तप् प्रत्ययः भवति। तर्हि तिच् प्रत्ययः भवति चेत् तत्र एवं भवति, तत्र किं भवति, तिच् प्रत्यये परे सन धातोः नकारस्य विकल्पेन आकारादेशः भवति। अनन्तरम् इति एकः पक्षः। धातोः लोपः भवति विकल्पेन। धातोः लोपः भवति इत्युक्ते धातोः अन्त्यस्य अलोन्त्यस्य अन्त्यस्य अलः लोपः भवति इत्युक्ते अन्तिमनकारस्य लोपः भवति। एकं तु नकारस्य स्थाने विकल्पेन आकारः भवति इति अस्ति, वैकल्पिकमस्ति आकारः। द्वितीयमस्ति नकारस्य लोपः वैकल्पेन भवति इति विषयद्वयम्। एतद्द्वयमपि वैकल्पिकमस्ति। द्वयमपि वैकल्पिकमस्ति इति कृत्वा तत्र किं भवति, तत्र रूपत्रयं भवति। एकं तु आकारादेशपक्षे एकं रूपं, नकारलोपः भवति तत्र एकं रूपं, नकारलोप अभावे आकारादेशाभावे च एकं रूपम्। एवं त्रिधा रूपाणि भवन्ति इति आशयः। सनधातोः भवति। अन्यतरस्यां ग्रहणं तत्र अस्ति। अन्यतरस्याम् इति सर्वत्र अस्ति। सनुतादित्यर्थे सातिः, सतिः, सन्तिः इति तत्र रूपत्रयं भवति। सनधातोः इदं रूपं सनोति इति। पश्यतु, सन धातु, सन धातोः इदं भवति सनति, सनोति। एतदस्ति सनोति इति। एतद् धातुः अस्ति सनुदाने। सनुदाने इति धातुः अस्ति। सनोति इति अस्ति। सनोतेः इति तत्र दत्तमस्ति। तस्मात् एषः धातुः भवति। पूर्वं यद् दर्शितं तन्न भवति। भुवादिगणस्य न भवति, तुदादिगणस्य भवति, तनादिगणस्य भवति। तत्र तनादिगणे एतत् अस्ति। तनादिकृभ्यः उ इति तत्र विकरणप्रत्ययः। सनोति, सनुतः, सन्वन्ति इति भवति। उभयपदी अस्ति। सनोति इति अस्ति। सनुतात् इति रूपं भवति तत्र आशीर्लिङ्गि लोट् लकारे सनुतात् इति भवति। तिच् प्रत्ययस्य उदाहरणम् अस्माभिः इदानीं द्रष्टव्यमस्ति। धातुः अस्ति सन्। सन् इति धातुः अस्ति। सन धातोः तिच् प्रत्ययः अनुबन्धलोपः पि इति भवति। तर्हि प्रथमं किमित्युक्तं, प्रथमं विकल्पनियमः अस्ति, नकारस्य स्थाने आकारादेशः भवति। तर्हि स आ ति इति वैकल्पिकः विषयः। स आ सवर्णदीर्घे सा इति भवति, साति इति भवति। सुप्रत्ययरुत्ते विसर्गे सातिः इति प्रथमं रूपम्। द्वितीयः नियमः अस्ति धातोः लोपः। धातोः लोपः न भवति, तस्य अन्तिमवर्णस्य लोपः भवति। तर्हि अत्र सन अनन्तरं ति इति भवति। अन्तिमवर्णस्य लोपे तत्र सा अनन्तरं ति मिलित्वा सति इति भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे द्वितीयं रूपं सतिः इति भवति। एतद्द्वयमपि विकल्पं। यदि कोऽपि विकल्पः नास्ति, यदि कोऽपि विकल्पः नास्ति तर्हि सन अनन्तरं ति मिलित्वा सन्ति इति भवति। सुप्रत्ययरुक्ते विसर्गे सन्तिः इति भवति। एवं सन्तिः इति रूपं भवति। एवं त्रिधा अत्र रूपाणि भवन्ति। पश्यतु, यदि नकारस्य स्थाने आकारादेशः भवति चेत् साति इति रूपं, नकारस्य लोपः भवति चेत् सतिः इति रूपं, यदि उभयमपि न भवति तर्हि सन्तिः इति रूपम्। एवं तस्य प्रक्रिया अस्ति। तदेव तत्र सूत्रे दत्तमस्ति।
सनुता सातिः सतिः सन्तिः इति उदाहरणम्। देवा येनं देयासुः देवदत्तः इति किञ्चित् आशीर्वादार्थः। देवता एतस्मै एतस्मै ददातु इति देवदत्तः इति प्रयोगः। अत्र एतदेव उदाहरणम् अस्माभिः द्रष्टव्यं। देवदत्तः इति अस्ति। देवा येनं देयासुः इति देवता इसे दे दे इति आशीर्वादार्थे देवदत्तः इति शब्दः। तत्र क्तप् प्रत्ययान्तः शब्दः। कथमस्ति इत्युक्ते देव शब्दः उपपदमस्ति, दा धातुः अस्ति, धा धातोः तप् प्रत्ययः भवति। तत्पूर्वसूत्रं तिच् तिच् तौ इति सूत्रं, दा धातोः तप् प्रत्ययः। दा धातोः तप् प्रत्ययः भवति चेत् तत्र किं भवति? दाता इति भवति। पकारस्य लोपः दाता इति भवति। तत्र अग्रे अस्ति दो दत् खोः इति एकं सूत्रम्। दो दद घोः इति एकं सूत्रमस्ति। तेन सूत्रेण तत्र किं भवति पश्यामि, दर्शयामि। एतदस्ति सूत्रं, पश्यतु। दो दद् घोः इति सूत्रेण दा इत्येतस्य गुसप्ञकस्य दद् इत्ययम् आदेशः भवति इति अस्ति। पश्यतु, दद् इति आदेशः भवति दा इत्यस्य स्थाने। दा इत्यस्य स्थाने दद् इति आदेशः भवति। तर्हि ता चर्त्वं भवति। चर्त्वं भवति चेत् किं भवति? दद् दा धातोः स्थाने दद् इत्यादेशः भवति। दकारस्य चर्त्वे दत्त इति भवति। चकारस्य चर्त्वे तद् देवशब्देन सह तस्य योगः, देवशब्देन सह समासः भवति। तर्हि देव दत्त इति भवति। इति शब्दः सुप्रत्ययरुक्ते विसर्गे देवदत्तः इति एवं तस्य प्रयोगः भवति। अत्र देवदत्तः इति नाम यद् वयं श्रुतवन्तः तद् भिन्नं, तत् विषयः भिन्नः। अत्रापि संज्ञा अस्ति, नाम संज्ञा एव अस्ति। तत्र एतत् सर्वं संज्ञा अस्ति कस्यचित् यदा एवं नाम्ना यदा वयं प्रयोगं कुर्मः तर्हि एवं भवति। देवदत्तः संज्ञायाम् इति पूर्वमेव उक्तमस्ति। तदेव वयं पूर्व उदाहरणेषु अपि एवं भवति। रन्ति देवः इत्यादि उदाहरणानि वयं जानीमः। अस्तु, एतावदस्ति तस्य विवरणम्। एतद् देवदत्तः इति शब्दः निष्पन्नः। सनः तिचि लोपश्च अन्यतरस्याम् इति सूत्रं। सनोतेः तिच् तिच्यात्वं, सनोतेः तिचि तिच् प्रत्यये परे आत्वं वा सा लोपश्च वा इति उक्तं। सनुता सातिः सतिः सन्ति, एतत् तप्रत्ययस्य उदाहरणम् एतदपि उक्तं। तर्हि एतावदेव तस्य विवरणम् एतदेव अस्ति। इदानीं वयम् अग्रे गच्छामः। अलम खल्वोः प्रतिषेधयोः प्राचां त्वा इति अस्ति। त्वा इति प्रत्ययविधायकं सूत्रमस्ति। अलम खल्वोः प्रतिषेधयोः प्राचां त्वा इति सूत्रम्। अलम अनन्तरं खलु इति शब्दद्वयम्। अलम च खलुश्च, अलम च खलुश्च तत्र इतरेतरयोगद्वन्द्वः अलम खलु इति भवति। तयोः इति अलम खल्वोः इति भवति। अलम खल्वोः इति अस्ति। पश्यतु, तत्र कति पदानि सन्ति? अलम खल्वोः इति सप्तमी द्विवचनं, प्रतिषेधयोः इति सप्तमी द्विवचनं, प्राचाम् इति षष्ठी बहुवचनं,
त्वा इति षष्ठी बहुवचन इति चत्वारि पदानि सन्ति। अलं खल्वोः प्रतिषेधयोः प्राचां त्वा इति अस्ति। तत्र कृत् इति पुनः अनुवर्तते। तद् वयं जानीमः यथा पूर्वम्। तत्र किं किं प्रतिपादयति इति वयं पश्यामः। निषेधार्थयोः अलं खल्वोः इति अस्ति। निषेधार्थे विद्यमानानां वर्तमानयोः अलम् इति अनन्तरं खलु इति शब्दद्वयम्। अलम् इति शब्दस्य भिन्नार्थकः, नानार्थः अलं खलु इति शब्दद्वयमपि नानार्थः अस्ति। तेषु एकः अर्थः अस्ति निषेधः। खलु इत्यस्य निषेधार्थः अस्ति, अलम् इत्यस्यापि निषेधार्थः। तस्मिन् अर्थे वर्तमाने सति इत्युक्ते निषेधार्थे वर्तमानयोः अलं खलु इति शब्दयोः उपपदत्वे सति तौ द्वौ पदौ उपपदं भवति चेत् धातोः त्वप्रत्ययः भवति। एवमस्ति। प्रतिषेधार्थयोः अलं खल्वोः उपपदयोः त्वा स्यात् इति सिद्धान्तकौमुद्याम् अस्ति। प्रतिषेधार्थयोः अलं खल्वोः उपपदयोः किं भवति? त्वा स्यात् इति सूत्रार्थः। अत्र प्राचाम् इति शब्दः अस्ति। प्राचाम् इति विशेषार्थः नास्ति। प्राचां ग्रहणं पूजार्थम् इति उक्तं। पूर्विकाणाम् आचार्याणां तत्र किमर्थं? तेषां पूजार्थं तद्दत्तमस्ति। तत्र विशेषतया तस्य कोऽपि अर्थः नास्ति। प्राचामिति ग्रहणे प्राचीनानाम् आचार्याणां किमर्थं? प्राचां ग्रहणं पूजार्थं, तेषां किञ्चित् आदरार्थं पूर्वतन आचार्य इति तावदेव अस्ति। अत्र कश्चन नियमः अस्ति। अत्र समासः न भवति इति दत्तम्। उपपदसमासः न भवति अत्र। तदर्थमेव एकम् आनुषङ्गिकः विषयः अत्र दत्तः अस्ति। तद् वयं पश्यामः किमस्ति। प्रथमम् अलं खल्लु प्रतिषेधयोः प्राचां त्वा इति तत् वयं पश्यामः। तत्र अमैव इति अस्ति। अमैवाव्ययेन इति नियमान् नोपदेश न उपपदसमासः इति अस्ति। तत्र किं कारणमिति तद् अनन्तरं पश्यामः। तत्र एवमस्ति, अलं दत्वा इति उदाहरणं पश्यामः। तत् सन्दर्भानुसारम् अहं तस्य उदाहरणम्। अलं दत्वा इत्युक्ते मत दो, नहीं देना चाहिए, मा ददातु इत्यर्थः। तस्मिन् अर्थे अस्ति तत् प्रयोगः। अलं दत्वा इति प्रयोगः एवं भवति। तत्र अलम् इति अस्ति, अनन्तरं दा धातु अस्ति। दा धातोः अनेन प्रत्यये अनेन सूत्रेण अलं खल्वोः प्रतिषेधार्थे अस्ति। अलं खल्वोः इति तत्र सूत्रेण तत्र किं भवति? त्वाप्रत्ययः भवति। त्वाप्रत्ययः भवति, अनुबन्धलोपः भवति। अनुबन्धलोपः भवति चेत् त्वा इति त्वा इति भवति। अलं दा त्वा इति भवति। अनेन सूत्रेण त्वाप्रत्ययः भवति। तत्र दत्वा इति भवति। दा त्वा अस्ति। तत्र एकं सूत्रमस्ति, तद् दत्तमस्ति अत्र पश्यतु। दा दद्घोः इति एकं सूत्रम्। दा दद्घोः इति सूत्रेण अत्र दा इत्यस्य स्थाने किं भवति? अलम् अनन्तरं दा इत्यस्य स्थाने दद इति आदेशः भवति। दद इति आदेशः अनेन सूत्रेण। तदनन्तरं त्वा इति भवति। तर्हि अलं तत्र दकारस्य दकारस्य चर्त्वे तत्र किं भवति?
दत्त्वा इति भवति। अलं दत्त्वा इति भवति। दत्त्वा दत्त्वा इति भवति। तत्र सुप्रत्ययः भवति। सुप्रत्ययः भवति चेत् त्वातु तुं कुसुनः इति कुसुनः इति सूत्रेण तस्य अव्ययसंज्ञा अस्ति, भवन्तः जानन्ति। त्वा इति प्रत्ययस्य अव्ययसंज्ञा, तस्मात् सुप्रत्ययः भवति चेदपि किं भवति, अव्ययाद् आप्सुपः इति सूत्रेण तस्य लोपः भवति। अव्ययाद् आप्सुपः इति तस्य लुक् लोपः भवति। तर्हि दत्त्वा इत्येव तत्र रूपं भवति। अलं दत्त्वा इत्येव अस्ति। इदानीं प्रश्नः एषः, अलम् अनन्तरं दत्त्वा एतयोर्मध्ये उपपदसमासः भवितुम् अर्हति। उपपदसमासः भवितुम् अर्हति अलम् अनन्तरं दत्त्वा इति। तत्र एवमस्ति, अव्ययेन सह समासः भवति चेत् केवलम् अम् इति अन्ते भवति, तादृशप्रत्ययानामेव भवति इति तत्र अयं नियमः अस्ति। तदेव अमैवाव्ययेन इति नमुल् इत्यादि अन्ते यद्भवति तत् पश्यतु, अत्र एवं नियमः अस्ति। पूर्वेण सह समासे सिद्धे नियमार्थं वचनं, नियमः अस्ति अत्र। अव्ययेन उपपदस्य यः समासः भवति सः अमा एव भवति, न अन्येन इति अस्ति। अमा इत्युक्ते नमुल् इत्यादि प्रत्ययाः भवन्ति, तत्र तुमुन् इत्यादि अम् इति अन्ते भवति, तत्र तुमुन् न भवति, अम् नमुल् इत्यादि प्रत्ययाः यत्र भवन्ति तादृशानामेव समासः भवति। अन्य अव्ययसंज्ञकाः यदि परे भवन्ति तत्र समासः न भवति इति नियमः क्रियते। अमैव अव्ययेन इति, अव्ययेन उपपदस्य यः समासः सः अमा एव भवति, न तु अन्येन इति अस्ति। तत्र पश्यतु, तत्र अमैव अव्ययेन इति अत्र अधिकविवरणं नास्ति, केवलं तस्य अर्थः दत्तः अस्ति। पश्यतु, दानेन किञ्चिदपि साध्यं नास्ति इत्यर्थः। एतस्य अर्थः अलं दत्त्वा इत्यस्य अर्थः कः, दानेन किञ्चिदपि साध्यं नास्ति इति तावदेव। तर्हि अलं दत्त्वा इति, तर्हि अनेन नियमेन अमैव अव्ययेन इति नियमेन तत्र किं न भवति, तत्र समासः न भवति, समासनिषेधः भवति। तर्हि अलं दत्त्वा इत्येव भवति, तावदेव तत्र विवरणमस्ति। तदनन्तरम् आचार्यः समयानुसारं तत्र एकस्य सूत्रस्य इतोपि स्मारणं कारयति। एतत् सूत्रमस्ति, एतस्य सूत्रस्य अपि स्मारणं कारयति। एतस्य सूत्रस्य आशयः कः, एतस्य सूत्रस्य स्मारणस्य अपेक्षा एतदर्थमस्ति, किं सूत्रमस्ति अस्माकम्, अलं खलु। अत्र पश्यतु, एतस्य सूत्रस्य आचार्यः स्मारणं कारयति। इदं सूत्रमपि वयं पश्यामः। घूमास्तागापा जहातिसां हलि इति सूत्रमस्ति। घूमास्तागापा जहातिसां हलि, यत्र किं भवति, तत्र ईकारादेशविधायकं सूत्रं धातुः, तत्र पा धातुः अस्ति। अत्र पश्यतु, एषः विषयः। अत्र एतस्य ईकारादेशः भवति, हल् प्रत्ययः, हल् परे इति अस्ति, हलि। एतदेव एकवारं तत्र द्रष्टव्यमस्ति। पीत्वा खलु इति उदाहरणं, पीत्वा खलु एतदस्ति उदाहरणं। पीत्वा खलु, पानेन साध्यं नास्ति इत्यर्थः। पीत्वा खलु इत्युक्ते पानेन साध्यं नास्ति इति तस्य अर्थः। तत्र पश्यामः वयं, पाने तत्र एवमस्ति, पा धातु अस्ति, पा अनन्तरं खलु। यदा अनेन सूत्रेण तत्र त्वा इति प्रत्ययः, त्वा प्रत्ययः भवति चेत् तत्र त्वा इति अवशिष्यते। एतदपि अस्ति, तत्र उपपदमस्ति, निषेधार्थक खलु। तर्हि पा त्वा इति तिष्ठति। पा त्वा इति तिष्ठति चेत् तत्र घूमास्तागापा जहातिसां हलि इति सूत्रेण तत्र पा इत्यस्य आकारस्य ईकार आदेशः भवति।
तर्हि तत्र किं भवति पीत्वा इति भवति त्वा अनन्तरं खलु इति भवति मिलित्वा पीत्वा खलु अत्रापि अनेन पूर्वोक्त अमैवाव्ययेन इति तत्र नियमः समासः न भवति समासः न भवति एवं व्यस्तरूपेणैव व्यस्तमेव रूपं भवति पीत्वा खलु इति अव्ययः अव्ययसंज्ञा अस्ति इति कृत्वा तत्र सुप्रत्ययस्य लुक् लोपः भवति अव्ययात् आप्सुपः इति नियमानुसारं तर्हि तत्रापि पीत्वा खलु इति तत्र एवं विवरणमस्ति एतत् तस्य उदाहरणमस्ति पीत्वा खलु इति तत्र आचार्यः किञ्चित् दलप्रयोजनं दर्शयति पश्यतु तत्र अलं खल्वोः इति किमर्थम् इति अस्ति प्रतिषेधार्थयोः अलं खल्वोः प्रयोगे त्वा भवति अन्य प्रतिषेधार्थकशब्दानां योगे न भवति इति दर्शयितुं पश्यतु मा कार्षीत् इति मा अपि प्रतिषेधार्थकशब्दः परन्तु तस्य योगे त्वा प्रत्ययः न भवति मा कृत्वा इति प्रयोगः न भवति मा कार्षीत् इति तत्र प्रयोगः एतदेव तत्र तावदेव अत्र मनोरमायां किमपि नास्ति तावदेव अस्ति प्रतिषेधयोः किम् इति अस्ति प्रतिषेधार्थकशब्दयोः एव सर्व अलं शब्दस्य योगे अयं प्रयोगः न सर्वेषां सर्व अर्थेषु वर्तमानानाम् अलं वा खलु वा इत्यनयोः योगे न भवति यत्र प्रतिषेधार्थः अस्ति तत्रैव भवति अन्यत्र तु न भवति अन्यत्र न भवति तद्दर्शयितुमेव आचार्यः तत्र किं दत्तवान् तत्र प्रतिषेधयोः इति दत्तवान् तेन पश्यतु अलङ्कारः इति अस्ति तत्र अलङ्कारः इत्यर्थे अलङ्कृत्वा इति प्रयोगः न भवति अलङ्कारः इति अलङ्कारः एव भवति तत्र एवं न भवति इत्यर्थः इति तावत्पर्यन्तम् एतस्य सूत्रस्य विवरणमस्ति तदनन्तरं वयम् अग्रे गच्छामः उदीचा माङः व्यतिहारे इति व्यतिहारे अर्थे व्यतिहारः अर्थः इति वयं वदामः व्यतिहारः इत्युक्ते अदला बदला इति वदति खलु हिन्दीभाषायां तत् किं भवति अहं किञ्चित् अन्यत् ददामि भवन्तः किञ्चित् अन्यत् मह्यं यच्छन्तु यदा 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 अहं गां ददामि भवन्तः अजं ददातु इति एकस्य कृते अपरं यत् स्वीकरोति इति तद् व्यतिहारः इत्यर्थः व्यतिहारार्थे माङः त्वा स्यात् अपूर्वकालार्थमिदम् इति उक्तम् व्यतिहारार्थे व्यतिहारः विनिमयः व्यतिहारस्य विनिमय इति अर्थं वयं स्वीकुर्मः व्यतिहारो विनिमयः इति पश्यतु अत्र व्यतिहारो विनिमयः समानकर्तृकयोः पूर्वकाले इत्यनेन सिद्धिमाशङ्क्य अपूर्वकालार्थमिदं तत्र पश्यतु एतस्मिन् अर्थे किं भवति मा धातोः उदीचा माङः व्यतिहारे त्वा प्रत्ययः भवति इति उक्तं त्वा माङ धातोः त्वा प्रत्ययः उदीचाम् इति अस्ति तत्र उदीचाम् इति उदे उत्तरदेशवर्ती आचार्याणां मते इत्यर्थः उदीचाम् इति उदीचाम् इति उत्तरदेशवर्ती आचार्याणां मते एवमस्ति व्यतिहारार्थे कः प्रत्ययः भवति त्वा प्रत्ययः भवति माङ धातुः तर्हि प्रश्नः समानकर्तृकयोः पूर्वकाले इति सूत्रमस्ति तेन सूत्रेणैव त्वा प्रत्ययः भवति खलु अत्र तर्हि पुनः इदानीं नवीनस्य सूत्रस्य आवश्यकता का इति अस्ति तत्र तु पूर्वकालार्थे त्वा प्रत्ययः भवति अत्र अपूर्वकालार्थमिति अत्र पूर्वकालः इति विवक्षा नास्ति त्रिषु कालेषु अपि चलति तदेव अपूर्वकाल इति तत्र उक्तम् अर्थात् पूर्वकालिकक्रियां विना त्वा प्रत्ययस्य निमित्तम् इदं सूत्रम् आरब्धम् अन्य समानकर्तृकयोः पूर्वकाले इत्यत्र पूर्वकालः विवक्षितः अस्ति अत्र पूर्वकालस्य आवश्यकता नास्ति अत्र पूर्वकालविवक्षा नास्ति इत्यर्थः तदेव दर्शयितुं तत्र पूर्वकालः पूर्वकालः इति तत्र अपूर्वकालार्थम् इदम् इति वाक्यं तत्र दत्तमस्ति अपूर्वकालार्थम् इदम् इति तस्य आशयः समानकर्तृकयोः पूर्वकाले इति सूत्रेण
त्वाप्रत्यये प्राप्ते पुनः किमर्थम् इदं सूत्रम् इति प्रश्ने तस्य उत्तरमस्ति अत्र पूर्वकालविवक्षा नास्ति, त्रिषु कालेषु अपि अत्र विषयः भवति इति अस्ति तस्य आशयः। मेघप्रणिधाने इति धातुः अस्ति, तस्य विषयः एषः। माङः इत्युक्ते तत्र एवं ज्ञातव्यम् अस्माभिः, माङः इत्युक्ते मेङ् धातुः अस्ति, मेङ् धातोः विषयः। मेङ् धातोः माङ् इति तत्र आत्मनिर्देशः कृतः। मेङ् प्रणिधाने इति धातुः अस्ति, मेङ् प्रणिधाने इति तस्य माङ् इति न अनुबन्धकृतम् अनेजन्तत्वम् इति नियमः। एतस्मिन् विषये अहम् अग्रिमे वर्गे श्वः प्रतिपादयिष्यामि। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, इदानीं पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।